शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीशाद्यासु मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युस्तं नमामि गजाननम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीमक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दु शङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। गोष्पदीकृतवारीशं मशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे अनिलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने संस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामळम्। वामे भूमिसुता पुरस्तु हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वाय्वादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान्। मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामळम्। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। वाल्मीकिगिरिसम्भूता रामाम्भोनिधिसङ्गता श्रीमद् रामायणी गङ्गा पुनाति भुवनत्रयम्। वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिम्।
जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयस्वामी की जय। सद्गुरुनाथ महाराज की जय। अथ श्रीमद्वाल्मीकीय रामायणे बालकाण्डे 14 सर्गः। अथ संवत्सरे पूर्णे तस्मिन् प्राप्ते तुरङ्गमे सरैवाश्चोत्तरे तीरे राज्ञो यज्ञोऽभ्यवर्तत। ऋष्यशृङ्गं पुरस्कृत्य कर्मचक्रुर्द्विजर्षभाः। अश्वमेधे महायज्ञे राज्ञोऽस्य सुमहात्मनः। कर्म कुर्वन्ति विधिवद् याजका वेदपारगाः। यथा विधि यथा न्यायं परिक्रामन्ति शास्त्रतः। प्रवर्ग्यं शास्त्रतः कृत्वा तथैवोपसदं द्विजाः। चक्रुश्च विधिवते सर्वम् अधिकं कर्म शास्त्रतः। अभिपूज्य तदा हृष्टाः सर्वे चक्रुर्यथा विधि। प्रातः सवनपूर्वाणि कर्माणि मुनिपुङ्गवाः। ऐन्द्रश्च विधिवद् दत्तो राजा चाभिषुतो नघः। माध्यन्दिनं च सवनं प्रावर्तत यथाक्रमम्। तृतीयसवनं चैव राज्ञोऽस्य सुमहात्मनः। चक्रुस्ते शास्त्रतो दृष्ट्वा यथा ब्राह्मणपुङ्गवाः। आह्वयाञ्चक्रिरे तत्र शक्रादीन् विबुधोत्तमान्। ऋष्यशृङ्गादयो मन्त्रैः शिक्षाक्षरसमन्वितैः। गीतिभिर्मधुरैः स्निग्धैः मन्त्राह्वानैर्यथार्हतः। होतारो ददुरावाह्य हविर्भागान् दिवौकसां। न चाहुतमभूत्तत्र स्खलितं वा न किञ्चन। दृश्यते ब्रह्मवत्सर्वं क्षेमयुक्तं हि चक्रिरे। न तेष्वः सुश्रान्तो वा क्षुधितो वा न दृश्यते। नाविद्वान् ब्राह्मणः कश्चिन्नाशतानुचरस्तथा। ब्राह्मणा भुञ्जते नित्यं नाथवन्तश्च भुञ्जते। तापसा भुञ्जते चापि श्रमणाश्चैव भुञ्जते। वृद्धाश्च व्याधिताश्चैव स्त्रीबालाश्च तथैव च। अनिशं भुञ्जमानानां न तृप्तिरुपलभ्यते। दीयतां दीयतामन्नं वासांसि विविधानि च। इति सञ्चोदितास्तत्र तथा चक्रुरनेकशः। अन्नकूटाश्च दृश्यन्ते बहवः पर्वतोपमाः। दिवसे दिवसे तत्र सिद्धस्य विधिवत्तदा। नानादेशादनुप्राप्ताः पुरुषाः स्त्रीगणास्तथा। अन्नपानैः सुविहिताः तस्मिन् यज्ञे महात्मनः। अन्नं हि विधिवत् स्वादु प्रशंसन्ति द्विजर्षभाः। अहो तृप्ता स्म भद्रं ते इति शुश्राव राघवः। स्वलङ्कृताश्च पुरुषा
ब्राह्मणान् पर्यवेशयन् उपासन्ते च तानन्ये सुमृष्टमणिकुण्डलाः कर्मान्तरे तदा विप्रा हेतुवादान् बहूनपि प्राहुः सुवाग्निमनोधीराः परस्परजिगीषया दिवसे दिवसे तत्र संस्तरे कुशलाद्विजाः सर्वकर्माणि चक्रुस्ते यथा शास्त्रं प्रचोदिताः नाषडङ्गविदत्रासीन्नाव्रतो न बहुश्रुतः सदस्यास्तस्य वैराग्यो नावादकुशलो द्विजः प्राप्ते यूपोच्छ्रये तस्मिन् षड्बैल्वाः खादिरास्तथा तावन्तो बिल्वसहिताः पर्णिनश्च तथा परे श्लेष्मातकमयोदिष्टो देवदारुमयस्तथा द्वावेव तत्र विहितौ बाहुव्यस्तपरिग्रहौ कारिताः सर्व एवैते शास्त्रज्ञैर्यज्ञकोविदैः शोभार्थं तस्य यज्ञस्य काञ्चनालङ्कृता भवन् एकविंशतियूपास्ते एकविंशत्यरत्नयः वासोभिरेकविंशद्भिः एकैकं समलङ्कृताः विन्यस्ता विधिवद् सर्वे शिल्पिभिः सुकृता दृढाः अष्टास्त्रयः सर्व एव श्लक्ष्णरूपसमन्विताः आच्छादितास्ते वासोभिः पुष्पैर्गन्धैश्च पूजिताः सप्तर्षयो दीप्तिमन्तो विराजन्ते यथा दिवि इष्टकाश्च यथा न्यायं कारिताश्च प्रमाणतः चितोऽग्निर्ब्राह्मणैस्तत्र कुशलैः शिल्पकर्मणि सचित्यो राजसिंहस्य सञ्चितः कुशलैर्द्विजैः गरुडो रुक्मपक्षो वै त्रिगुणोऽष्टादशात्मकः नियुक्तास्तत्र पशवः तत्तदुद्दिश्य दैवतम् उरगाः पक्षिणश्चैव यथा शास्त्रं प्रचोदिताः शामित्रे तु हयस्तत्र तथा जलचराश्च ये ऋषिभिः सर्वमेवैतन्नियुक्तं शास्त्रतस्तदा पशूनां 300 तत्र यूपेषु नियतं तदा अश्वरत्नोत्तमं तत्र राज्ञो दशरथस्यः कौसल्यातं हयं तत्र परिचर्यसमन्ततः कृपाणैर्विससारैनं त्रिभिः परमया मुदा पतत्रिणा तदा सार्धं सुस्थितेन च चेतसा अवसद्रजनीमेकां कौसल्या धर्मकाम्यया होताध्वर्युस्तथोद्गाता हस्तेन समयोजयन् महिष्या परिवृत्याथ वावातामपरां तथा पतत्रिणस्तस्य वपामुद्धृत्य नियतेन्द्रियः ऋत्विक्परमसम्पन्नः क्षपयामास शास्त्रतः धूमगन्धं वपायास्तु जिघ्रति स्म नराधिपः यथा कालं यथा न्यायं निर्णुदन् पापमात्मनः हयस्य यानि चाङ्गानि
तानि सर्वाणि ब्राह्मणाः अग्नौ प्रास्यन्ति विधिवत् समस्ताः षोडशर्त्विजः प्लक्षशाखासु यज्ञानाम् अन्येषां क्रियते हविः अश्वमेधस्य यज्ञस्य वैतसौ भागयिष्यते त्र्यहोऽश्वमेधः सङ्ख्यातः कल्पसूत्रेण ब्राह्मणैः चतुष्टोममहस्तस्य प्रथमं परिकल्पितम् उक्थ्यं द्वितीयं सङ्ख्यातम् अतिरात्रं तथोत्तरं कारितास्तत्र बहवो विहिताः शास्त्रदर्शनात् ज्योतिष्टोमायुषी चैवम् अतिरात्रौ च निर्मितौ अभिजिद्विश्वजिच्छैवम् आप्तोर्यामौ महाक्रतुः प्राचीं होत्रे ददौ राजा दिशं स्वकुलवर्धनः अध्वर्यवे प्रतीचीं तु ब्रह्मणे दक्षिणां दिशम् उद्गात्रे तु तथोदीचीं दक्षिणैषा विनिर्मिता अश्वमेधे महायज्ञे स्वयंभूविहिते पुरा क्रतुं समाप्य तु तदा न्यायतः पुरुषर्षभः ऋत्विग्भ्यो हि ददौ राजा धरां तां कुलवर्धनः एवं दत्त्वा प्रहृष्टो भूः श्रीमानिक्ष्वाकुनन्दनः ऋत्विजस्त्वद्ब्रुवन् सर्वे राजानं गतकिल्बिषम् भवानेव महीं कृत्स्नाम् एको रक्षितुमर्हति न भूम्या कार्यमस्माकं नहि शक्ताः स्म पालने रथास्वाध्यायकरणे वयं नित्यं हि भूमिप निष्क्रयं किञ्चिदेवेह प्रयच्छतु भवानिति मणिरत्नं सुवर्णं वा गावो यद्वा समुद्यतं तत्प्रयच्छ नृपश्रेष्ठ धरण्यानप्रयोजनम् एवमुक्तो नरपतिः ब्राह्मणैर्वेदपारगैः गवां शतसहस्राणि दशतेभ्यो ददौ नृपः दशकोटिं सुवर्णस्य रजतस्य चतुर्गुणं ऋत्विजस्तु ततः सर्वे प्रददुः सहिता वसु ऋष्यशृङ्गाय मुनये वसिष्ठाय च धीमते ततस्ते न्यायतः कृत्वा प्रविभागं द्विजोत्तमाः सुप्रीतमनसः सर्वे प्रत्यूचुर्मुदिता भृशम् ततः प्रसर्पकेभ्यस्तु हिरण्यं सुसमाहितः जाम्बूनदं कोटिसङ्ख्यं ब्राह्मणेभ्यो ददौ तदा दरिद्राय द्विजायाथ हस्ताभरणमुत्तमम् कस्मैचिद्याचमानाय ददौ राघवनन्दनः ततः प्रीतेषु विधिवद् द्विजेषु द्विजवत्सलः प्रणाममकरोत्तेषां हर्षव्याकुलितेन्द्रियः तस्याशिषोऽथ विविध ब्राह्मणैः समुदाहृताः उदारस्य नृवीरस्य धरण्यां पतितस्य च ततः प्रीतमना राजा प्राप्य यज्ञमनुत्तमम् पापापहं स्वर्णयनं दुस्तरं पार्थिवर्षभैः ततो ब्रवीदृश्यशृङ्गं राजा दशरथस्तदा कुलस्य वर्धनं तत्तु कर्तुमर्हसि सुव्रता तथेति च स राजानम् उवाच द्विजसत्तमः
भविष्यन्ति सुता राजन् चत्वारस्ते कुलोद्वहाः स तस्य वाक्यं मधुरं निशम्य प्रणम्य तस्मै प्रयतो नृपेन्द्रः जगामहर्षं परमं महात्मा तं ऋष्यशृङ्गं पुनरप्युवाच। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 14 सर्गः। जानकीकान्तस्मरणं जय जय राम राम आञ्जनेयस्वामी की जय। सद्गुरुनाथ महाराज की जय। स्वस्ति प्रजाभ्य परिपालयन्तां न्याय्येन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधना सधना सन्तु जीवन्तु शरदां शतम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनम्। शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत्तत्ते भवतु मङ्गलम्। यन्मङ्गलं सुपर्णस्य विनता कल्पयत्पुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम्। मङ्गलं कोसलेन्द्राय महनीय गुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम्। अमृतोत्पादने दैत्यान् घ्नतो वज्रधरस्य यत् अदितिर्मङ्गलं प्रादात् तत्ते भवतु मङ्गलम्। त्रीन् विक्रमान् प्रक्रमतो विष्णोरमिततेजसः यदासीन् मङ्गलं राम तत्ते भवतु मङ्गलम्। ऋषयः सागराद्वीपा वेदालोकादिशश्च ते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयेत्तत्। जानकीकान्तस्मरणं जय जय राम राम आञ्जनेयस्वामी की जय। सद्गुरुनाथ महाराज की जय।